श्री श्रीचण्डी अष्टोत्तरशतनामावलिः ॐ महेश्वर्यै नमः ॐ महादेव्यै नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलाय नमः ॐ लज्जाय नमः ॐ भगवत्यै नमः ॐ वन्द्याय नमः ॐ भवान्यै नमः ॐ पापनासिन्यै नमः ॐ चण्डिकायै नमः ॐ कालरात्र्यै नमः ॐ भद्रकाल्यै नमः ॐ अपराजितायै नमः ॐ महाविद्यायै नमः ॐ महामेधायै नमः ॐ महामायायै नमः ॐ महाबलायै नमः ॐ कात्यायन्यै नमः ॐ जयायै नमः ॐ दुर्गायै नमः ॐ मन्दारवनवासिन्यै नमः ॐ आर्यायै नमः ॐ गिरिसुताय नमः ॐ दात्र्यय नमः ॐ महिषासुरघातिन्यै नमः ॐ सिद्धियै नमः ॐ बुद्धिदायै नमः ॐ नित्यायै नमः ॐ वरदायै नमः ॐ वरवर्णिन्यै नमः ॐ अम्बिकायै नमः ॐ सुखदायै नमः ॐ सौम्याय नमः जगन्मात्रे नमः ॐ शिवप्रियायै नमः ॐ भक्तसन्तापसंहत्यै नमः ॐ सर्वकामप्रपूरिन्यै नमः ॐ जगत्कर्त्यै नमः ॐ जगद्दात्र्यै नमः ॐ जगत्पालनत्परयाय नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ भीमायै नमः ॐ त्रिपुरसुन्दत्यै नमः ॐ अपर्णायै नमः ॐ ललितायै नमः ॐ विद्यायै नमः ॐ पूर्णचन्द्रनिबाननायै नमः ॐ चामुण्डाय नमः ॐ चतुरायै नमः ॐ चन्द्रायै नमः ॐ गुणत्रयविभागिन्यै नमः ॐ हेरम्बजनन्यै नमः ॐ काल्यै नमः ॐ त्रिगुणाय नमः ॐ यशोधराय नमः ॐ उमायै नमः ॐ कलशहस्तायै नमः ॐ दैत्यदर्पनिघादिव्यै नमः ॐ बुद्ध्यै नमः ॐ कान्त्यै नमः ॐ क्षमायै नमः ॐ शान्त्यै नमः ॐ पुष्ट्यै नमः ॐ तुष्ट्यै नमः ृत्यै नमः ॐ मत्यै नमः ॐ दगायै नमः ॐ धीरायै नमः ॐ गौर्यै नमः ॐ शकम्भर्यै नमः ॐ शिवायै नमः ॐ अष्टसिद्धिप्रदायै नमः ॐ वामायै नमः ॐ शिववामाङ्गवासिन्यै नमः ॐ धर्मदायै नमः ॐ धनदाय नमः ॐ श्रीदायै नमः ॐ कामदायै नमः ॐ मोक्षदायै नमः ॐ अपरायै नमः ॐ चित्स्वरूपायै नमः ॐ चिदानन्दायै नमः ॐ जयश्रियै नमः ॐ नमः जयदायिन्यं सर्वमङ्गलमाङ्गल्याय नमः ॐ जगत्त्रयहितैषषिन्यै नमः ॐ शर्वाण्यै नमः ॐ पर्वात्यै नमः ॐ धन्यायै नमः ॐ स्कन्दमात्रे नमः ॐ अखिलेश्वर्यै नमः ॐ प्रसन्नार्तिहराय नमः ॐ देव्यै नमः ॐ सुभगायै नमः ॐ कामरूपिण्यै नमः ॐ निराकारायै नमः ॐ साकारायै नमः ॐ महाकाल्यै नमः ॐ सुरेश्वत्यै नमः ॐ शर्वान्यै नमः ॐ श्रद्धायै नमः ॐ ध्रुवायै नमः ॐ कृत्यायै नमः ॐ रुन्यै नमः ॐ भक्तवत्सलायै नमः ॐ सर्वशक्तिसमायुकायै नमः ॐ शरण्यायै नमः ॐ सत्यकामदायै नमः इति श्री चण्डी अष्टोत्तरशतनामावली सम्पूर्णम्